ఓం శ్రీ సాయిరామ్. భగవాన్ శ్రీ సత్యసాయి బాబా వారి దివ్య చరణారవిందాలకు అనంతకోటి ప్రణామాలు సమర్పించుకుంటూ ప్రేక్షక శ్రోతలందరినీ ఈనాటి వేదం శిక్షణ తరగతికి సాదరంగా ఆహ్వానిస్తున్నాం. ఈనాడు మనం బ్రహ్మానందవల్లిలోని 3వ భాగాన్ని నేర్చుకోబోతున్నాం. నేర్చుకునే ముందు గణపతి ప్రార్థనా మంత్రంతో కార్యక్రమాన్ని ప్రారంభించుకుందాం. గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्. నేను ఒకసారి చెప్తాను, మీరు తిరిగి 2 సార్లు దాన్ని రిపీట్ చేయండి. అసన్నేవ సభవతి असन्नेव स भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् असद्ब्रह्मेति वेद चेत् असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद अस्ति ब्रह्मेति चेद्वेद अस्ति ब्रह्मेति चेद्वेद सन्तमेनन्ततो विदुरिति सन्तमेनन्ततो विदुरिति सन्तमेनन्ततो विदुरिति तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातोऽनुप्रश्नाः अथातोऽनुप्रश्नाः उता विद्वानमुल्लोकं प्रेत्य उता विद्वानमुल्लोकं प्रेत्य उता विद्वानमुल्लोकं प्रेत्य कश्चन गच्छति कश्चन गच्छति कश्चन गच्छति आहो विद्वानमुल्लोकं प्रेत्य आहो विद्वानमुल्लोकं प्रेत्य आहो विद्वानमुल्लोकं प्रेत्य कश्चित् समश्नुता कश्चित् समश्नुता कश्चित् समश्नुता सोकामयता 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 बहुस्यां प्रजा येति बहुस्यां प्रजा येति बहुस्यां प्रजा येति सतपोतप्यता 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 सतपस्तप्त्वा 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 इदगुं सर्वमसृजत इदगुं सर्वमसृजत इदगुं सर्वमसृजत यदिदं किञ्च यदिदं किञ्च यदिदं किञ्च तत्सृष्ट्वा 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 तदेवानुप्राविशत् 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 तदनुप्रविश्य तदनुप्रविश्य सच्चत्यच्चाभवत् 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 निरुक्तं च निरुक्तं
निरुक्तं च निरुक्तं च निरुक्तं च निरुक्तं च निरुक्तं च निलयनं च निलयनं च निलयनं च निलयनं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च विज्ञानं च सत्यं च नृतं च सत्यमभवत् सत्यं च नृतं च सत्यमभवत् सत्यं च नृतं च सत्यमभवत् यदिदं किञ्च यदिदं किञ्च यदिदं किञ्च तत्सत्यमित्याचक्षते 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 तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति ఈ పారాగ్రాఫ్ ని మనం ఒకసారి కలిపి చెప్పుకుందాం. असन्नेव एव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनन्ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातोऽनुप्रश्नाः उता विद्वानमुल्लोकं प्रेत्य कश्चन गच्छति आहो विद्वानमुल्लोकं प्रेत्य कश्चित् समश्नुतावो सोकामयता बहुस्यां प्रजा येति सतपोतप्यता सतपस्तप्त्वा इदगुं सर्वमसृजत यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्चत्यच्चाभवत् निरुक्तं च निरुक्तं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च सत्यं च ऋतं च सत्यमभवत् यदिदं किञ्च तत्सत्यमित्याचक्षते तदप्येष श्लोको भवति असद्वा इदमग्र आसीत् असद्वा इदमग्र आसीत् असद्वा इदमग्र आसीत् ततो वै सदजायत ततो वै सदजायत ततो वै सदजायत तदात्मानग्स्वयमकुरुत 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 तस्मात् तत्सुकृतमुच्यत इति तस्मात् तत्सुकृतमुच्यत इति तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतं यद्वै तत्सुकृतं यद्वै तत्सुकृतं रसो वै सः रसो वै सः रसो वै सः रसगुह्येवायं लब्ध्वानन्दे भवति रसगृह्येवायं लब्ध्वानन्दे भवति रसगृह्येवायं लब्ध्वानन्दे भवति को ह्येवान्यात् कः प्राण्यात् को ह्येवान्यात् कः प्राण्यात् को ह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् यदेष आकाश आनन्दो न स्यात्
यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति एष ह्येवानन्दयाति एष ह्येवानन्दयाति यदा ह्येवैष यदा ह्येवैष यदा ह्येवैष एतस्मिन्नदृश्येनात्म्ये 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 निरुक्ते निलयने निरुक्ते निलयने निरुक्ते निलयने अभयं प्रतिष्ठां विन्दते अभयं प्रतिष्ठां विन्दते अभयं प्रतिष्ठां विन्दते एतस्मिन्नदृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते एतस्मिन्नदृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते एतस्मिन्नदृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते यदा ह्येवैष एतस्मिन्नदृश्ये नात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते यदा ह्येवैष एतस्मिन्नदृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते यदा ह्येवैष एतस्मिन्नदृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते अथ सोऽभयं गतो भवति अथ सोऽभयं गतो भवति अथ सोऽभयं गतो भवति यदा ह्येवैष यदा ह्येवैष यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते एतस्मिन्नुदरमन्तरं कुरुते एतस्मिन्नुदरमन्तरं कुरुते यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते अथ तस्य भयं भवति अथ तस्य भयं भवति अथ तस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्य तत्त्वेव भयं विदुषो मन्वानस्य तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति तदप्येष श्लोको भवति तदप्येष श्लोको भवति ఇప్పుడు ఈ రెండో పారాగ్రాఫ్ని మనం ఒకసారి కలిపి చెప్పుకుందాం. असद्वा इदमग्रासीत् ततो वै सदजायत तदात्मानग्स्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतं रसो वै सः रसगुह्येवायं लब्ध्वानन्दी भवति को ह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति यदा ह्येवैष एतस्मिन्नदृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते अथ सोऽभयं गतो भवति यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते अथ तस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति. ఈనాటి బ్రహ్మానందవల్లిలోని మూడో భాగాన్ని ముగించే ముందు ఈరోజు నేర్చుకున్నటువంటి లైన్స్ అన్నీ కలిపి ఒకసారి చెప్పుకుందాం. వచ్చే వారం 4వ ఆఖరి భాగాన్ని మనం నేర్చుకుందాం.
असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनन्ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातोऽनुः प्रश्नाः उत विद्वानमुल्लोकं प्रेत्य कश्चन गच्छति आहो विद्वानमुल्लोकं प्रेत्य कश्चित् समश्नुता सोकामयता बहुस्यां प्रजा येति सतपोतप्यता सतपस्तप्त्वा इदगुं सर्वमसृजत यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्चत्यच्चाभवत् निरुक्तञ्च निरुक्तञ्च निलयनञ्च निलयनञ्च विज्ञानञ्च विज्ञानञ्च सत्यञ्चारुतञ्च सत्यमभवत् यदिदं किञ्च तत्सत्यमित्याचक्षते तदप्येष श्लोको भवति असद्वा इदमग्र आसीत् ततो वै सदजायत तदात्मानग् स्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतं रसो वै सः रसगृह्येवायं लब्ध्वा नन्दी भवति को ह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति यदा ह्येवैष एतस्मिन्न दृश्ये नात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते अथ सो भयं गतो भवति यदा ह्येवैष एतस्मिन्नुदरमन्तरं कुरुते अथ तस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर हरिः ॐ तत्सत् श्री साईश्वरार्पणमस्तु ॐ शान्ति शान्ति शान्तिः।